क्षीरेण स्नपयामि दधिक्रामुन्नाकार्षं धिक्कारश्वस्य वाजिनः सुरभिनोमुखाकरत्प्राणायुगं विकाश दधिनः स्नपयामि मन्दुभातारुदयते मधुश्चन्दवः काश्मीर स्वस्ति न इंद्रो वृत्रश्रवाः स्वस्ति न पूषा विश्वेदाः स्वस्ति न इंद्रो वृत्रश्रवाः स्वस्ति न पूषा विश्वेदाः ओम लम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं मर्तासि त्वमेव सर्वं खलुतारम् अवानुचानमाशिष्यम् अपश्चात् त्वां सच्चिदानन्दयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वयि लयमेषति सर्वं जयितं त्वं प्रत्यक्ष नित्युत गायत्री छन्दः गणपतिर्देवता ओम गम गणपति प्रचोदयात् एकदन्तं चतुरस्तं पाशुमङ्कुशधारिणो रथं च वर्धमस्तयुक्ताङ्गं रक्तपुष्पैः पूजितो भक्तान् गम्भीरं देवं जगत्कारणमच्युतो आविर्भूतमूर्तये नमो नमः भद्रं कर्णे विसृण्याम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्त्रीरङ्ग इत्तुष्टुवागं सस्तनाभिः पश्येम देवतमुदायोः स्वस्ति न इन्द्रो वृत्रश्रवाः स्वस्ति न पूषा विश्वे అసలు విగ్రహాలతో రాలేదా అభిషేక పాత్ర